बोले श्री देवाय देव छत्रपति त्रिलोकीनाथ प्रथम तीर्थंकर श्री आदि प्रभु आदिनाथ भगवान की जय। देवाय देव गजराज श्री मुनि भगवान की जय। देवाय देव गजराज श्री पद्मप्रभु भगवान की जय। हे देवाय देव छत्रपति त्रिलोकीनाथ प्रथम तीर्थंकर श्री आदिनाथ भगवान, आप आज श्रावण शुक्ल अष्टमी गुरुवार के दिन परम पूज्य आचार्य गुरु हरेश्वर श्री दिव्य सागर जी महाराज के आशीर्वाद से आपको शांति धारा करते विनती करते कि प्रभु ये वैश्विक महामारी से सब जीव का कल्याण करे, सब जीव को साधना करे, सब जीव को सुख समृद्धि प्रदान करे। यही भावना के साथ आज की शांति धारा हम सब की ओर से हमारे पुण्यार्जन के लिए बड़े निर्वाही देवी गजानन श्री आदिनाथ भगवान की जय। देवाई देवी गजानन श्री परम भगवान की जय। देवाई देवी गजानन श्री वासुदेवनाथ भगवान की जय। देवाई देवी गजानन श्री चौरसिंह भगवान की जय। देवाई देवी गजानन श्री शांतिनाथ भगवान की जय। ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य। श्री विक्रागाय नमः। ओम नमो हरते भगवते श्रीमते श्री पार्श्वतीर्थंकराय श्री आदिनाथ तीर्थंकराय द्वादश प्रसिद्धाय सुज्ञान पवित्राय सर्वज्ञाय स्वयंभूये सिद्धाय बुद्धाय परमात्मा निपुणस्ताय अयोगमय संसार कपिमन्नाय अनंतस्नाय अनंत ज्ञानाय अनंत क्रियाय अनंत सुखाय सिद्धाय बुद्धाय परमपुरुषाय सत्य ज्ञानाय सत्य ब्रह्मे रणीन गुलाम मुनिका विषयाधिका सावसायिक प्रमुख शतो सर्व सत्नाशनाय घाति कर्म विनाशनाय अघाति कर्म विनाशनाय अपाय अस्माकं चिन्ता विविधा रोग्यों चिन्ता विविधा अधिकामं चिन्ता विविधा प्रतिकामं चिन्ता विविधा क्रोधं चिन्ता विविधा अक्षिं चिन्ता विविधा सर्वसत्वं चिन्ता विविधा सर्वोत्सर्गं चिन्ता विविधा सर्वविघ्नं चिन्ता विविधा सर्वभयं चिन्ता विविधा स्वराजभयं चिन्ता विविधा स्वचोरभयं चिन्ता विविधा स्वदुष्भयं चिन्ता विविधा समृद्धभयं चिन्ता विविधा सर्वात्मचक्रभयं चिन्ता विविधा सर्वमन्त्रं चिन्ता विविधा स्वशूलरोगं चिन्ता विविधा स्वक्षयरोगं चिन्ता विविधा स्वकुष्ठरोगं चिन्ता विविधा स्वदुर्रोगं चिन्ता विविधा स्वधर्मालिं चिन्ता विविधा स्वजन्मालिं चिन्ता विविधा स्वगजमालिं चिन्ता विविधा सर्वोष्मालिं चिन्ता विविधा सर्वोमालिं चिन्ता विविधा सर्वमहिष्मालिं चिन्ता विविधा स्वधान्यमालिं चिन्ता विविधा वृक्षमालिं चिन्ता विविधा सर्वगुल्मालिं चिन्ता विविधा सर्वपत्रमालिं चिन्ता विविधा सर्वपुष्पमालिं चिन्ता विविधा सर्वफलमालिं चिन्ता विविधा स्वराष्ट्रमालिं चिन्ता विविधा स्वदेशमालिं चिन्ता विविधा सर्वविश्वमालिं चिन्ता विविधा सर्वसात्विकभयं चिन्ता विविधा सर्वेद्रियं चिन्ता विविधा सर्वोनियं चिन्ता विविधा सर्वकर्माष्टकं चिन्ता विविधा। सुदर्शन महाराज मम चक्रविकं तेजोबल सर्ववीर्य शान्तिं कुरु कुरु भजनानन्तरं कुरु कुरु पुण्यानन्तरं कुरु कुरु गोकुलानन्तरं कुरु कुरु सुरग्रामनगर केतकरवतमन्तनमन्तदोनु शोभानन्तरं कुरु कुरु लोकानन्तरं कुरु कुरु देशानन्तरं कुरु कुरु यजमानानन्तरं कुरु कुरु सर्वदुःखमनन ददवजोजकुटुम्बसिकं यस्मिन् अवंशिमार्गस्वस्य सिद्धते वैश्विक महामारी संकट निवारणार्थ सर्व संकटराय भारत वर्षमा जगमुनिमाना संविधानमा जगन्ना पावन चरणोમાં મન વચન કાર્ય વારંવાર નમોસ્તુ નમોસ્તુ નમોસ્તુ। સમસ્ત મુનિ સંઘના સ્વાસ્થ્ય, સમસ્ત મુનિ સંઘના આચાર્ય નામેતુ અમદાવાદ નગરે હાટકેશ્વર ગામે સાક્ષાત વિરાજમાન પરમ પૂજ્ય આચાર્ય ગુરુદેવ શ્રી निर्भय सागर जी महाराज के पावन चरणों में मन वचन कार्य वारंवार नमोस्तु नमोस्तु नमोस्तु। समस्त मुनि संघना स्वास्थ्य, समस्त मुनि संघना आचार्य नामेतु शांतिधारा पुण्यादि परिवार से सकल दिगंबर जैन कलो समाज शांतिधारा देखने वाले, शांतिधारा सुनने वाले, शांतिधारा करने वाले सकल दिगंबर जैन समाज से सर्वेषां शांतिरस्तु सदास्तु, तुष्टिरस्तु सदास्तु, पुष्टिरस्तु सदास्तु, कांतिरस्तु सदास्तु, कल्याणमस्तु सदास्तु, सुखमस्तु सदास्तु, नित्यमारोग्यमस्तु सदास्तु, दीर्घायुरस्तु सदास्तु, विजयोस्तु सदास्तु, शक्तिरस्तु सदास्तु, भक्तिरस्तु सदास्तु, अस्माकं कलोन्नगरे समृद्धिरस्तु सदास्तु, मूलगोत्र जन्मदानं सदास्तु, चतुर्वास्तु यमलिनाथ कल्पनाथ पुस्तकनाथ सिद्धनाथ मुनिसुनाथ देवीनाथ पार्श्वनाथ आदिनाथ शांतिनाथ महाविश्वामित्र ब्रह्मा नित्यनेन मन्त्रं शान्त्यद कल्पोल धारावासनं ओम ऋषिमन्तमवन्तं कृपासनं पुष्पादि महावीर पर्यंत चतुर्देव अधर्मादि परीक्षिता भारत देशे गुजरात प्रांते कलोल नाम नगर देशे क्षेत्र देवाई देवी गजराज से आदिनाथ योगजन मंदिरे मासानुमास श्रेष्ठ मासे श्रावण मासे शुक्लपक्षे अष्टमी। द्वादशी तिथि पुण्यादिकानां सहस्रादिकानां सकल कर्मक्षयार्थं जलधारा सहित शांतिधारा करोति स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिकांताय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। ओम ह्रीं जगत शांतिकराय श्री शांतिनाथाय नमः। सर्वत्र शांति गुरु गुरु स्वाहा। सर्वत्र शांति गुरु गुरु स्वाहा। सर्वत्र शांति गुरु गुरु स्वाहा। संभोजिकानां प्रतिपालकानां यतीन्द्र सामान्यतबोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञं करोतु शान्तिं भगवान् दिनेश। करोतु शान्तिं भगवान् दिनेश। करोतु शान्तिं भगवान् दिनेश। बोले निर्वैरी गजराज सिंह आदिनाथ भगवान की जय। हे गजराज सिंह वासुपूज्यनाथ भगवान की जय। हे गजराज सिंह चौरसिद्धंकर भगवान की जय। हे गजराज सिंह शांतिनाथ भगवान की जय। आज के आनंद की जय।